श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। ज्ञानानन्दभगं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। स्वतःसिद्धं शुद्धस्फटिकपटिभूभृत्प्रतिभटम् सुधासद्रेचेभिर्द्युतिभिरवदातत्रिभुवनम् अनन्तैस्त्रय्यन्ते रणुविहितहेषाहलहलम् हताशेषावद्यं हयवदनमीडीमहिमहः। समाहारः साम्नां प्रतिपदभृशां धामयजुषां नगः प्रत्यूहानां लहरिविदतिर्बोधजलधेः कदा दर्भक्षुभ्यत्कदककुलकोलाहलभवम् हरद्वन्तर्ध्वान्तं हयवदनहेषाहलहलः। प्राची सन्ध्या काचिदन्तर्निशायाः प्रज्ञादृष्टेरञ्जनश्रीरपूर्वा वक्त्री वेदानुभातु मे वाजिवक्त्रा वागीशाख्या वासुदेवस्य मूर्तिः। विशुद्धविज्ञानघनस्वरूपम् विज्ञानविश्राणनबद्धदीक्षम् दयानिधिं देहभृतां शरण्यं देवं हयग्रीवमहं प्रपद्ये। अपौरुषेयैरपि वाक्प्रपञ्चैः अद्यापि ते भूतिमदृष्टपारां स्तुवन्नहं मुग्ध इति त्वयैव कारुण्यतो नाथ कटाक्षणीयः। दाक्षिण्यरम्या गिरिशस्य मूर्तिः देवी सरोजासनधर्मपत्नी व्यासादयोऽपि व्यपतेष्य वाचः स्फुरन्ति सर्वे तव शक्तिलेशैः। मन्दो भविष्यन्निगतं विरिञ्चो वाचां निधे वञ्चितभागधेयः। दैत्यापनीतान्तगैव भूयोऽपि अध्यापकिष्यो निगमान्न चेत्त्वं वितर्कढोलां व्यवधूय सत्त्वे बृहस्पतिं वर्तयसे गतस्त्वं तेनैव देवत्रिदशेश्वराणाम् अस्पृष्टढोलागितबाधिराज्यम् अग्नौ समिद्धार्चिषि सप्ततन्तोः आतस्थिवान् मन्त्रमयं शरीरम् अकण्डसारैर्हविषां प्रदानैः आप्यायनं व्योम सदां विधत्से। यन्मूलमेदृक्प्रतिभाति तत्त्वं यामूलमाम्नाय बहाद्रुमाणां तत्त्वेन जानन्ति विशुद्धसत्त्वाः। तामक्षरामक्षरमातृकां त्वाम् अव्याकृताद्व्याकृतवानसि त्वं नामानि रूपाणि च यानि पूर्वं शंसन्ति तेषां च रमां प्रतिष्ठां वागेश्वरत्वां त्वदुपज्ञवाचः। मुग्धेन्दुनिष्यन्दविलोभनीयां मूर्तिं तवानन्दसुधाप्रसूतिं विपश्चितश्चेतसि भावगन्ते वेलामुधारामिव दुग्धसिन्धोः। मनोगतं पश्यति यः सदा त्वां मनीषिणां मानसराजहंसं स्वयं पुरोभावविवादबाजः किं कुर्वते तस्य गिरो यथार्हम्। अभिक्षणार्थं कलयन्ति ये त्वाम् आप्लावयन्तं विशदैर्मयूखैः वाचां प्रवाहैरनिवारितैस्ते मन्दाकिनीं मन्दयितुं क्षमन्ते। स्वामिन् भवध्यानसुताभिषेकात् वहन्ति धन्याः पुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलम् अङ्गेष्विवानन्दतु पङ्गुरन्तम्। स्वामिन् प्रतीचा हृदयेन धन्याः त्वद्यानचन्द्रोदयवर्धमानम् अमान्तमानन्दपयोधिपन्तः पयोभिरक्ष्णां परिवाहयन्ति स्वैरानुभावास्त्वदधीनभावाः समृद्धवीर्यास्त्वदनुग्रहेण विपश्चितो नातधरन्ति मायां वैहारिकीं मोहनपिञ्जिकां ते। प्राङ्निर्मितानां तपसां विपाकाः प्रत्यग्रश्रेकसम्पदो मे समेधिशीरस्त्वपादपद्मे सङ्कल्पचिन्तापनगः प्रणामाः विलुप्तमूर्धन्यलिपिक्रमाणां सुरेन्द्रचूडापदलालितानां त्वदङ्घ्रिराजीवरजः कटानां भूयान् प्रसादो मयि नाथ भूयात्। परिस्फुरन्नूपुरचित्रभानु प्रकाशनिर्धूततमोऽनुषङ्गां पदद्वयीन्ते परिचिन्महेन्तः प्रबोधराजीवविभातसन्ध्याम् त्वत्किङ्करालङ्करणोचितानां त्वयैव कल्पान्तरपालितानां मञ्जुप्रणादं मणिनूपुरन्ते मञ्जूषिकां वेदगिरां प्रतीमः सञ्चिन्तयामि प्रतिपादशास्तान् सन्धुक्षयन्तं समयप्रदीपान् विज्ञानकल्पद्रुवपल्लवाभं व्याख्यानमुद्रामधुरं करं ते चित्ते करोमि स्फुरिताक्षमालम् स्वयेतरं नाथकरं त्वदीयम् ज्ञानामृतोदञ्चनलं पटानां लीलाघटीयन्त्रमिवाश्रितानां प्रबोधसिन्धोररुणैः प्रकाशैः प्रबालसङ्घातविवोद्वहन्तम् विभावके देव सपुस्तकं ते वामं करं दक्षिणमाश्रितानां दमांसि भित्त्वा विशदैर्मयूखैः सम्प्रीणयन्तं विदुषश्च घोरान् निशामके त्वां तव पुण्डरीके शरद्घने चन्द्रमिव स्फुरन्तम् दिशन्तु मे देव सदा त्वदीयाः दयातरङ्गानुचराः कटाक्षाः श्रोत्रेषु पुंसाममृतं क्षरन्ति सरस्वतीं संश्रितकामधेनुं विशेषवित्पारिषदेषु नाथ विदग्धगोष्ठी समराङ्गणेषु जिगीषितो मे कवितार्किकेन्द्रान् जिह्वाग्रसिंहासनमभ्युपेयाः त्वां चिन्तयन् त्वन्मयतां प्रपन्नः त्वामुद्गृणन् शब्दमकेन धाम्ना स्वामिन् समाजेषु समेधिशीय स्वच्छन्दवादाः वबद्धशूरः नानाविधानामगतिः कलानां न चापि तीर्थेषु कृतावतारः ध्रुवं तवानाथ परिग्रहायाः नवं नवं पात्रमहं दयायाः अकम्पनीयान्यपनीतिभेदैः अलङ्कृशीरन् हृदयं मदीयं शङ्काकलङ्कापगमोज्ज्वलानि तत्त्वानि संयञ्चि तव प्रसादात् व्याख्यामुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषन्नः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन् माम् आविर्भूयादनघमहिमा मानसे वागधीशः व्याख्यामुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषन्नः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन् माम् आविर्भूयादनघमहिमा मानसे वागधीशः वागर्धसिद्धिहेतोः पठतः हयग्रीवसंस्तुतिं भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचिता मेधा वागर्थसिद्धिहेतोः पठतः हयग्रीवसंस्तुतिं भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचिता मेधा कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।